स्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गताम् अवतारांश्च तस्याष्टौ विख्यातान् वक्रतुण्डावतारश्च देहिना ब्रह्मधारकः मत्सरासुरहन्ता सिंहवानगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखो स्मृतः महोदर इति ख्यातो ज्ञानब्रह्म प्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगस्मृता गजानन सविज्ञेय साङ्ख्येभ्य सिद्धिदायकः लोभासुरर च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखोगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम कामासुर प्रदाहकः मयूरवाहनश्चायं सौरमात्मधर स्मृतः वतारश्च शेषवाहनमुच्यते ममासुरबृहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखोवाहनताम् प्राप्तः श्रीवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशां शाविनायकः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारका स्वानन्दवासतारी स गणेशां प्रकथते स्वानन्दे योगीर्भिदृष्टौ ब्रह्मणि नात्र स्यावताररूपाश्चाष्ट विघ्नहर्णा स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि माया तत्र स्वयं लीला भविष्यति सुपुत्र संयोगे मौनभावश्च समाधि प्राप्यते जनैः भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिप्राप्यते परा योगात्मक योगात्मकगणेशान् ब्रह्मणस्पतिवाचकः तत्र शान्तिसमाख्याता योगरूपा जनै कृता ना शान्तिप्रभेदश्च स्थाने स्थाने प्रकथते शान्तिनानां शान्तिरूपा सा योगशान्तिप्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुहं कथितं वत्सते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रथमस्तोत्रविधं शोकविनाशनं धनधान्य समृद्ध्यादि प्रथं भावीन संशयः क्षाणा साधनं ब्रह्मदायकं भक्तिदृढत्करं चैव भविष्यति न संशय इति मुद्गलपुराणान्तर्गतं गणेशावतार स्तोत्रं सम्पूर्णं स्तोत्रं सम्पूर्णम् अवतारश्च गणेशस्य महात्मनः न कथां वक्तुं मया वर्षशतैरपि सङ्क्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश्च कस्याष्टौ विख्यातान् ब्रह्मधारता वक्रतुण्डावतारश्च देहिना ब्रह्मधारकः मत्सरासुरहन्ता सिंहवानगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखो स्मृतः इति ख्यातो ज्ञानब्रह्म प्रकाशकः मोहासुरस्य शत्रुर्वै गजानन गजाननः सविज्ञेयसाङ्ख्येभ्यः सिद्धिदायकः लोभासुरर्प्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारकोच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मभर स्मृतः रश्च शेषवाहनमुच्यते ममासुरबृहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखोवाहनताम् प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशां शाभिनायकः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारका स्वानन्दवासतारी स गणेशां प्रकथते स्वानन्दे योगिर्भिदृष्टब्रह्मणि नात्र वताररूपाश्चाष्ट विघ्नहर्णा स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्र संयोगे मौनभावश्च समाधि प्राप्यते जनैः भजने भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिप्राप्यते परा योगात्मकगणेशानां ब्रह्मणस्पतिवाचकः तत्र शान्ति समाख्याता योगरूपा कृता ना शान्तिप्रभेदश्च स्थाने स्थाने प्रकथते शान्तिनानां शान्तिरूपा सा योगशान्तिप्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परं ब्रह्म भूतेन लभ्यते परं गुह्यं गद्वितं वत्ससे लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं स्तोत्र स्तोत्रविधं शोकविनाशनं धनधान्य समृद्ध्यादि प्रथं भावीन संशयः ममोक्षाणा साधनं ब्रह्मदायकं दृढकरं चैव भविष्यति न संशय इति मुद्गलपुराणान्तर्गतं गणेशातार स्तोत्रं सम्पूर्णं स्तोत्रं सम्पूर्णम् स्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि सङ्क्षेपेण प्रवक्षामि मुख्यानां मुख्यतां गताम् अवतारांश्च तस्याष्टौ विख्यातान्